नमो भगवते वासुदेवाय ॐ श्रीकृष्ण परमात्मने नमः तव विलोकनाल्को विकाजन प्रमदसङ्गुला पङ्कजक्षण अमृतधारया सम्मृदायिव स्तिमिदं दोतुल् पुरोगदा तदनुकाजनाकल्कराम्बुजम् सपदि हृन्न देशम् विशङ्गिदा घनपयोधरे सन्निधाय सा पुलकसम्प्रदा तस्तुषीचिरम् तव विभो परा कोमलम् भुजम् निजगलान्तरे पर्यवेष्टय गलसमुदम् प्राणमारुदम् निरुन्धदीवादिहर्षुला अपतदत्र पकापि कामिनि तव मुखाम्बुजापुकचंविदम् प्रतिगृहय्यगल् बङ्गजे निदधीगदा पूर्णकामदाम् विगरुणो वने संविय माम् अपगतोसिका त्वामिक पृष इति सरोषया तावदेवया सजलोचनम् वीक्षितो भवान् इति मुदाकुलै वल्लबीजनै सममुभागदो यामुने तडे मृदुभुजाम्बरैः कल्पिदासने कृष्णभासुरे पञ्चशोभधा कदिविधा कृपागे विसम्बदो हृददयोदया के जिदाश्रिदे कचिद् ईदृशा माधृशेषु वित्यभिहितो भवान् वल्लबीजनै अयि कुमारिका नैव शङ्क्यदां कठिनदा मयि प्रेमकादरे मयितु चेतसो कृतमिदं मये चूजिवान् भवान् अयिनिशं म्यदां देववल्मलभा प्रियतमो जनो नेदृशो मम तदिह रहम्यदां रम्ययामिनीशनुवरोधमित्यालभो विभो इति दुरै मोदमेधुरै प्रजवधूजनैः सागमारमन् 高高的乌托邦。